ॐ श्री गणेशाय नमः। श्रीराम रक्षा स्तोत्रम् विनियोगः। अस्य श्रीराम रक्षा स्तोत्र मन्त्रस्य बुधकौशिक ऋषिः, श्री सीतारामचन्द्रो देवता, अनुष्टुप् छन्दः, सीता शक्तिः, श्रीमद् कीलकम्, श्रीरामचन्द्र प्रीत्यर्थे राम रक्षा स्तोत्र जपे पाठे विनियोगः। ध्यानम् ध्यायेदाजानुबाहुं धृतशरधनुषं बद्धपद्मासनस्थं पीतं वासोवसानं नौकमलदलस्पर्धिनेत्रं प्रसन्नं वामाङ्कारूढसीता मुखकमलमिल्लोचनं नीरदाभं नानालङ्कारदीप्तं ददतमुरजटामण्डनं रामचन्द्रं चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसा महापातकनाशनम् दात्वा नीलोत्पलश्यामं रामं राजीवलोचनम् जानकी लक्ष्मणोपेतं जटामुकुटमण्डितम् सासीतूर्णधनुर्बाणा पाणिं नक्ताञ्चरान्तकम् स्वलीलया जगत्रातुम् आविर्भूतम् अजं विभुम् राम रक्षां पठेत् प्राज्ञः पापघ्नीं सर्वकामदाम् शिरो मे राघवः पातु भालं दशरथात्मजा कौसल्येयो दृशो पातु विश्वामित्र प्रियः श्रुति घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः स्कन्दो दिव्यायुधः पातु भुजो भग्ने सकारमुखः करौ सीतापतिः पातु हृदयं दामदग्निजित् मध्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः सुग्रीवेशः कटी पातु सत्तनी हनुमत्प्रभुः उरु रघुत्तमा पातु रक्षः कुलविनाशकृत् जानुनी सेतुकृत् पातु जङ्गे दशमुखान्तकः पादो विभीषणः श्रीदा पादो रामोऽखिलं वपु एतां रामबलोपेतां रक्षां यः सुकृती पठेत् शचिरायुः सुखी पुत्री विजयी विनयी भवेत् पातालभूतलव्योमाचारणच्छद्मचारिणः न दृष्टमपि शस्ताक्षे रक्षितां रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो निलिप्यते पापै भुक्तिं मुक्तिं च विन्दति जगज्जगेत्रमन्त्रेण रामनाम्नाभिरक्षितम् यः कण्ठे धारयेतस्य करस्थाः सर्वसिद्धयः वज्रपञ्जरनामेदं यो रामकवचं स्मरेत् अव्याहताज्ञा सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हरः तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः आरामाकलवीक्षाणां विरामः सकलापदाम् अविरामस्त्रिलोकानां रामः श्रीमान् सनप्रभुः तरुणो रूपसम्पन्नौ सुकुमारो महाबलौ पुण्डरीकविशालाक्षौ चीरकृष्णाजिनाम्बरौ फलमूलासिनौ दान्तौ तापसौ ब्रह्मचारिणौ पुत्रो दशरथश्चेतो भ्रातरो रामलक्ष्मणौ शरण्यो सर्वसत्त्वानां श्रेष्ठो सरधनुष्मताम् रक्षाकुलनिहन्तारो त्रायतां नो रघुत्तमौ आत्मसज्जधनुषा विशस्पृशा वक्षया शृङ्गनिषङ्गशङ्गिनौ रक्षणाय मम रामलक्ष्मणा वग्रतः पथि सदैव गच्छताम् सन्नद्धः कवची खड्गी चापबाणधरो युवा गच्छन् मनोरथानश्यः रामा पातु स लक्ष्मणः रामो दाशरथिः शूरो लक्ष्मणानुचरो बली काकुत्सः पुरुषः पूर्णा कौशल्येयो रघुत्तमः वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः जानकी वल्लभः श्रीमान् अप्रमेयपरात्मः इत्येतानि जपन् नित्यं मद्भक्तः श्रद्धान्वितः। अश्वमेधाधिकं पुण्यं सम्प्राप्नोति निसंशयः। रामं दुर्वादलश्यामं पद्माक्षं पीतवाससं स्तुवन्ति नाभिर्दिव्येन ते संसारिणो नरा। रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्सं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीताया पतये नमः। श्रीराम राम रघुनन्दन राम राम। श्रीराम राम भरताग्रज राम राम। श्रीराम राम रणकरकस राम राम। श्रीराम राम शरणं भव राम राम। श्रीरामचन्द्र चरणो मनसा स्मरामि। श्रीरामचन्द्र चरणो वचसा गृह्णामि। श्रीरामचन्द्र चरणो शिरसा नमामि। श्रीरामचन्द्र चरणो शरणं प्रपद्ये। माता रामो मत्पिता रामचन्द्रः। स्वामी रामो मत्सखा रामचन्द्रः। सर्वस्वं मे रामचन्द्रो दयालुर्नान्यं जाने नैव जाने न जाने। दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा। पुरतो मारुति यस्य तं वन्दे रघुनन्दनम्। लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। कूजन्तं राम रामेति मधुरं मधुराक्षसम् आरुह्य कविताशाखां वन्दे वाल्मीकोकिलाम्। आपदां पहर्तारं दातारं सर्वसम्पदाम् लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। भर्जनं भवबीजानाम् अर्जनं सुखसम्पदाम् तर्जनं यमदूतानां राम रामेति गर्जनम्। रामो राजमणिः सदा विजयते रामं रमेशं भजे। रामेणाभिहता निशाचरचमो रामाय तस्मै नमः। रामानास्ति परायणं परतरं रामस्य दासोऽस्म्यहम्। रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर। राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। ध्यानं ध्यायेदाजानुबाहुं धृतशरधनुषं बद्धपद्मासनस्थं पीतं वासो वसानं नौकमलदलस्पर्धिनेत्रं प्रसन्नं वामाङ्कारूढसीता मुखकमलमिल्लोचनं नीरदाभं नानालङ्कारदीप्तं ददतमुरजटामण्डनं रामचन्द्रं चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसा महापातकनाशनम्। ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनम् जानकी लक्ष्मणोपेतं जटामुकुटमण्डितम् सासीतोर्धनुर्बाणा पाणिं नक्ताञ्चरान्तकम् स्वलीलया जगत्रातुम् आविर्भूतम् अजं विभुम्। राम रक्षां पठेत् प्राज्ञः पापघ्नीं सर्वकामदाम्। शिरो मे राघवः पातु भालं दशरथात्मजा। कौसल्येयो दृशो पातु विश्वामित्रः प्रियः श्रुति। घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः। जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः। स्कन्दो दिव्यायुधः पातु भुजो भग्ने सकारमुखः। करौ सीतापतिः पातु हृदयं दामदग्निजित्। मध्यं पातु खरध्वंसी नाभिं जाम्यवदाश्रयः। सुग्रीवेशः कटी पातु सप्तनी हनुमत्प्रभुः। उरु रघुत्तमा पातु रक्षः कुलविनाशकृत्। जानुनी सेतुकृत् पातु जङ्गे दशमुखान्तकः। पादो विभीषणः श्रीदा पादो रामोऽखिलं वपु। एतां रामबलोपेतां रक्षां यः सुकृती पठेत् स चिरायुः सुखी पुत्री विजयी विनयी भवेत्। पातालभूतलव्योमाचारणच्छद्मचारिणः न दृष्टमपि शस्ताक्षे रक्षितां रामनामभिः। रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो निलिप्यते पापै भुक्तिं मुक्तिं च विन्दति। जगज्जगेत्रमन्त्रेण रामनाम्नाभिरक्षितम् यः कण्ठे धारयेतस्य करस्थाः सर्वसिद्धयः। वज्रपञ्जरनामेदं यो रामकवचं स्मरेत् अव्याहताज्ञा सर्वत्र लभते जयमङ्गलम्। आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हरः। तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः। आरामाकलवीक्षाणां विरामः सकलापदाम् अविरामस्त्रिलोकानां रामः श्रीमान् सनप्रभुः। तरुणो रूपसम्पन्नौ सुकुमारौ महाबलौ पुण्डरीकविशालाक्षौ चीरकृष्णाजिनाम्बरौ फलमूलासिनौ दान्तौ तापसौ ब्रह्मचारिणौ पुत्रो दशरथश्चेतो भ्रातरौ रामलक्ष्मणौ। शरण्यो सर्वसत्त्वानां श्रेष्ठो सरधनुष्मताम् रक्षाकुलनिहन्तारौ त्रायतां नो रघुत्तमौ। आत्मसज्जधनुषा विशस्पृशा वक्षया शृङ्गनिषङ्गशङ्गिनौ रक्षणाय मम रामलक्ष्मणा वग्रतः पथि सदैव गच्छताम्। सन्नद्धः कवची खड्गी चापबाणधरो युवा गच्छन् मनोरथानश्यः रामा पातु स लक्ष्मणः। रामो दाशरथिः शूरो लक्ष्मणानुचरो बली काकुत्सः पुरुषः पूर्णा कौशल्येयो रघुत्तमः। वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः जानकी वल्लभः श्रीमान् अप्रमेयपरात्मः। इत्येतानि जपन् मद्भक्तः श्रद्धान्वितः अश्वमेधाधिकं पुण्यं सम्प्राप्नोति निसंशयः। रामं दुर्वादलश्यामं पद्माक्षं पीतवाससं स्तुवन्ति नाभिर्दिव्येन ते संसारिणो नरा। रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरम् काकुत्सं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकम् राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीताया पतये नमः। श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकरकस राम राम श्रीराम राम शरणं भव राम राम। श्रीरामचन्द्र चरणो मनसा स्मरामि श्रीरामचन्द्र चरणो वचसा गृह्णामि श्रीरामचन्द्र चरणो शिरसा नमामि श्रीरामचन्द्र चरणो शरणं प्रपद्ये। माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रो दयालुर्नान्यं जाने नैव जाने न जाने। दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा पुरतो मारुति यस्य तं वन्दे रघुनन्दनम्। लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। कूजन्तं राम रामेति मधुरं मधुराक्षसम् आरुह्य कविताशाखां वन्दे वाल्मीकोकिलाम्। आपदां पहर्तारं दातारं सर्वसम्पदाम्। लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। भर्जनं भवबीजानाम् अर्जनं सुखसम्पदाम् तर्जनं यमदूतानां राम रामेति गर्जनम्। रामो राजमणिः सदा विजयते रामं रमेशं भजे। रामेण विहता निशाचरचमो रामाय तस्मै नमः। रामानास्ति परायणं परतरं रामस्य दासोऽस्म्यहम्। रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर। राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। ध्यानम् ध्यायेदाजानुबाहुं धृतशरधनुसम्बद्धपद्मासनस्थं पीतं वासोऽवसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नं वामाङ्कारूढसीता मुखकमलमिल्लोचनं नीरदाभं नानालङ्कारदीप्तं ददतमुरजटामण्डनं रामचन्द्रम्। चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनम्। धात्वा नीलोत्पलश्यामं रामं राजीवलोचनम् जानकी लक्ष्मणोपेतं जटामुकुटमण्डितम् सासीतोर्धनुर्बाणा पाणिं नक्ताञ्चरान्तकम् स्वलीलया जगत्रातुम् आविर्भूतम् अजं विभुम्। राम रक्षां पठेत् प्राज्ञः पापाग्निं सर्वकामदाम् शिरो मे राघवः पातु भालं दशरथात्मजा। कौसल्येयो दृशो पातु विश्वामित्र प्रियः श्रुति घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः। जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः। स्कन्दो दिव्यायुधः पातु भुजो भग्ने सकारमुखः। करौ सीतापतिः पातु हृदयं दामदग्निजित्। मध्यं पातु खरध्वंसी नाभिं जाम्यवदाश्रयः। सुग्रीवेशः कटी पातु सत्तनी हनुमत्प्रभुः। उरु रघुत्तमा पातु रक्षः कुलविनाशकृत्। जानुनी सेतुकृत् पातु जङ्गे दशमुखान्तकः। पादो विभीषणः श्रीदा पादो रामोऽखिलं वपु। एतां रामबलोपेतां रक्षां यः सुकृती पठेत् सचिरायुः सुखी पुत्री विजयी विनयी भवेत्। पातालभूतलव्योमाचारणच्छद्मचारिणः न दृष्टमपि शस्ताक्षे रक्षितां रामनामभिः। रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो निलिप्यते पापै भुक्तिं मुक्तिं च विन्दति। जगज्जगेत्रमन्त्रेण रामनाम्नाभिरक्षितम् यः कण्ठे धारयेतस्य करस्थाः सर्वसिद्धयः। वज्रपञ्जरनामेदं यो रामकवचं स्मरेत् अव्याहताज्ञा सर्वत्र लभते जयमङ्गलम्। आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हरः। तथा लिखितवान् प्रातः प्रबुद्धो बुद्धकौशिकः। आरामाकलवीक्षाणां विरामः सकलापदाम् अविरामस्त्रिलोकानां रामः श्रीमान् सनप्रभुः। तरुणो रूपसम्पन्नौ सुकुमारो महाबलौ पुण्डरीकविशालाक्षो चीरकृष्णाजिनाम्बरौ फलमूलासिनौ दान्तो तापसो ब्रह्मचारिणौ पुत्रो दशरथश्चेतो भ्रातरो रामलक्ष्मणौ। शरण्यो सर्वसत्त्वानां श्रेष्ठो सरधनुष्मताम् रक्षाकुलनिहन्तारो त्रायतां नो रघुत्तमौ। आत्मसज्जधनुषा विशस्पृशा वक्षया शृङ्गनिषङ्गशङ्गिनौ रक्षणाय मम रामलक्ष्मणा वग्रतः पथि सदैव गच्छताम्। सन्नद्धः कवची खड्गी चापबाणधरो युवा गच्छन् मनोरथानश्यः रामा पातु स लक्ष्मणः। रामो दाशरथिः शूरो लक्ष्मणानुचरो बली काकुत्सः पुरुषः पूर्णा कौशल्येयो रघुत्तमः। वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः। जानकी वल्लभः श्रीमान् अप्रमेय पराक्रमः। इत्येतानि जपन् नित्यं मद्भक्तः श्रद्धान्वितः। अश्वमेधाधिकं पुण्यं सम्प्राप्नोति निसंशयः। रामं दुर्वादलश्यामं पद्माक्षं पीतवाससं स्तुवन्ति नाभिर्दिव्येन ते संसारिणो नरा। रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्सं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीताया पतये नमः। श्रीराम राम रघुनन्दन राम राम। श्रीराम राम भरताग्रज राम राम। श्रीराम राम रणकर्कश राम राम। श्रीराम राम शरणं भव राम राम। श्रीरामचन्द्र चरणो मनसा स्मरामि। श्रीरामचन्द्र चरणो वचसा गृह्णामि। श्रीरामचन्द्र चरणो शिरसा नमामि। श्रीरामचन्द्र चरणो शरणं प्रपद्ये। माता रामो मत्पिता रामचन्द्रः। स्वामी रामो मत्सखा रामचन्द्रः। सर्वस्वं मे रामचन्द्रो दयालुर्नान्यं जाने नैव जाने न जाने। दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा। पुरतो मारुति यस्य तं वन्दे रघुनन्दनम्। लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। कूजन्तं राम रामेति मधुरं मधुराक्षसम् आरुह्य कविताशाखां वन्दे वाल्मीकोकिलाम्। आपदां पहर्तारं दातारं सर्वसम्पदाम् लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। भर्जनं भवबीजानाम् अर्जनं सुखसम्पदाम् तर्जनं यमदूतानां राम रामेति गर्जनम्। रामो राजमणिः सदा विजयते रामं रमेशं भजे। रामेणाभिहता निशाचरचमो रामाय तस्मै नमः। रामानास्ति परायणं परतरं रामस्य दासोऽस्म्यहम्। रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर। राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। ध्यानं ध्यायेदाजानुबाहुं धृतशरधनुषं बद्धपद्मासनस्थं पीतं वासो वसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नं वामाङ्कारूढसीता मुखकमलमिल्लोचनं नीरदाभं नानालङ्कारदीप्तं ददतमुरजटामण्डनं रामचन्द्रं चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसा महापातकनाशनम्। ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनम् जानकी लक्ष्मणोपेतं जटामुकुटमण्डितम् सासीतोर्धनुर्बाणा पाणिं नक्ताञ्चरान्तकम् स्वलीलया जगत्रातुम् आविर्भूतम् अजं विभुम्। राम रक्षां पठेत् प्राज्ञः पापाग्निं सर्वकामदाम्। शिरो मे राघवः पातु भालं दशरथात्मजा। कौसल्येयो दृशो पातु विश्वामित्र प्रियः श्रुति। घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः। जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः। स्कन्दो दिव्यायुधः पातु भुजो भग्ने सकारमुखः। करौ सीतापतिः पातु हृदयं दामदग्निजित्। मध्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः। सुग्रीवे सह कटी पातु सप्तनी हनुमत्प्रभुः। उरु रघुत्तमा पातु रक्षः कुलविनाशकृत्। जानुनी सेतुकृत् पातु जङ्गे दशमुखान्तकः। पादो विभीषणः श्रीदा पादो रामोऽखिलं वपु। एतां रामबलोपेतां रक्षां यः सुकृती पठेत् स चिरायुः सुखी पुत्री विजयी विनयी भवेत्। पातालभूतलव्योमाचारणच्छद्मचारिणः न दृष्टमपि शस्ताक्षे रक्षितां रामनामभिः। रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो निलिप्यते पापै भुक्तिं मुक्तिं च विन्दति। जगज्जयकेत्रमन्त्रेण रामनाम्नाभिरक्षितम्। यः कण्ठे धारयेतस्य करस्थाः सर्वसिद्धयः। वज्रपञ्जरनामेदं यो रामकवचं स्मरेत्। अव्याहताज्ञा सर्वत्र लभते जयमङ्गलम्। आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हरः। तथा लिखितवान् प्रातः प्रबुद्धो बुद्धकौशिकः। आरामाकलवीक्षाणां विरामः सकलापदाम्। अविरामस्त्रिलोकानां रामः श्रीमान् सनप्रभुः। तरुणो रूपसम्पन्नौ सुकुमारो महाबलौ। पुण्डरीकविशालाक्षो चीरकृष्णाजिनाम्बरौ। फलमूलासिनौ दान्तो तापसो ब्रह्मचारिणौ। पुत्रो दशरथश्चेतो भ्रातरो रामलक्ष्मणौ। शरण्यो सर्वसत्त्वानां श्रेष्ठो सरधनुष्मताम्। रक्षाकुलनिहन्तारो त्रायतां नो रघुत्तमौ। आत्मसज्जधनुषा विशस्पृशा वक्षया शृङ्गनिषङ्गशङ्गिनौ। रक्षणाय मम रामलक्ष्मणा वग्रतः पथि सदैव गच्छताम्। सन्नद्धः कवची खड्गी चापबाणधरो युवा। गच्छन् मनोरथानश्यः रामा पातु स लक्ष्मणः। रामो दाशरथिः शूरो लक्ष्मणानुचरो बली। काकुत्सः पुरुषः पूर्णा कौशल्येयो रघुत्तमः। वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः। जानकी वल्लभः श्रीमान् अप्रमेयपरात्मः। इत्येतानि जपन् नित्यं मद्भक्तः श्रद्धान्वितः। अश्वमेधाधिकं पुण्यं सम्प्राप्नोति निसंशयः। रामं दुर्बादलश्यामं पद्माक्षं पीतवाससं। स्तुवन्ति नाभिर्दिव्येन ते संसारिणो नरा। रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरम्। काकुत्सं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकम्। राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं। वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं। रामाय रामभद्राय रामचन्द्राय वेधसे। रघुनाथाय नाथाय सीताया पतये नमः। श्रीराम राम रघुनन्दन राम राम। श्रीराम राम भरताग्रज राम राम। श्रीराम राम रणकर्कश राम राम। श्रीराम राम शरणं भव राम राम। श्रीरामचन्द्र चरणो मनसा स्मरामि। श्रीरामचन्द्र चरणो वचसा गृह्णामि। श्रीरामचन्द्र चरणो शिरसा नमामि। श्रीरामचन्द्र चरणो शरणं प्रपद्ये। माता रामो मत्पिता रामचन्द्रः। स्वामी रामो मत्सखा रामचन्द्रः। सर्वस्वं मे रामचन्द्रो दयालुर्नान्यं जाने नैव जाने न जाने। दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा। पुरतो मारुति यस्य तं वन्दे रघुनन्दनम्। लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं। कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं। वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। कूजन्तं राम रामेति मधुरं मधुराक्षसं। आरुह्य कविताशाखां वन्दे वाल्मीकोकिलाम्। आपदां पहर्तारं दातारं सर्वसम्पदाम्। लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। भर्जनं भवबीजानाम् अर्जनं सुखसम्पदाम्। तर्जनं यमदूतानां राम रामेति गर्जनम्। रामो राजमणिः सदा विजयते रामं रमेशं भजे। रामेण विहता निशाचरचमो रामाय तस्मै नमः। रामानास्ति परायणं परतरं रामस्य दासोऽस्म्यहम्। रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर। राम रामेति रामेति रमे रामे मनोरमे। सहस्रनाम तत्तुल्यं राम नाम वरानने। ध्यानम् ध्यायेदाजानुबाहुं धृतशरधनुषं बद्धपद्मासनस्थं पीतं वासोवसानं नौकमलदलस्पर्धिनेत्रं प्रसन्नं वामाङ्कारूढसीता मुखकमलमिल्लोचनं नीरदाभं नानालङ्कारदीप्तं ददतमुरजटामण्डनं रामचन्द्रम्। चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसा महापातकनाशनम्। ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनम्। जानकी लक्ष्मणोपेतं जटामुकुटमण्डितम्। सासीतूर्णधनुर्बाणा पाणिं नक्ताञ्चरान्तकम्। स्वलीलया जगत्रातुम् आविर्भूतम् अजं विभुम्। रामरक्षां पठेत् प्राज्ञः पापद्धिं सर्वकामदाम्। शिरो मे राघवः पातु भालं दशरथात्मजा। कौसल्येयो दृशो पातु विश्वामित्रः प्रियः श्रुति। घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः। जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः। स्कन्दो दिव्यायुधः पातु भुजो भग्ने सकारमुखः। करौ सीतापतिः पातु हृदयं दामदग्निजित्। मध्यं पातु खरध्वंसी नाभिं जाम्यवदाश्रयः। सुग्रीवेशः कटी पातु सप्तनी हनुमत्प्रभुः। उरु रघुत्तमा पातु रक्षः कुलविनाशकृत्। जानुनी सेतुकृत् पातु जङ्गे दशमुखान्तकः। पादो विभीषणः श्रीदा पादो रामोऽखिलं वपु। एतां रामबलोपेतां रक्षां यः सुकृती पठेत्। सचिरायुः सुखी पुत्री विजयी विनयी भवेत्। पातालभूतलव्योमाचारणच्छद्मचारिणः। न दृष्टमपि शस्ताक्षे रक्षितां रामनामभिः। रामेति रामभद्रेति रामचन्द्रेति वा स्मरन्। नरो निलिप्यते पापै भुक्तिं मुक्तिं च विन्दति। जगज्जगेत्रमन्त्रेण रामनाम्नाभिरक्षितम्। यः कण्ठे धारयेतस्य करस्थाः सर्वसिद्धयः। वज्रपञ्जरनामेदं यो रामकवचं स्मरेत्। अव्याहताज्ञा सर्वत्र लभते जयमङ्गलम्। आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हरः। तथा लिखितवान् प्रातः प्रबुद्धो बुद्धकौशिकः। आरामाकलवीक्षाणां विरामः सकलापदाम्। अविरामस्त्रिलोकानां रामः श्रीमान् सनप्रभुः। तरुणो रूपसम्पन्नौ सुकुमारो महाबलौ। पुण्डरीकविशालाक्षौ चीरकृष्णाजिनाम्बरौ। फलमूलासिनौ दान्तौ तापसौ ब्रह्मचारिणौ। पुत्रो दशरथश्चेतो भ्रातरो रामलक्ष्मणौ। शरण्यो सर्वसत्त्वानां श्रेष्ठो सरधनुष्मताम्। रक्षाकुलनिहन्तारो त्रायतां नो रघुत्तमौ। आत्मसज्जधनुषा विशस्पृशा वक्षया शृङ्गनिषङ्गशङ्गिनौ। रक्षणाय मम रामलक्ष्मणा वग्रतः पथि सदैव गच्छताम्। सन्नद्धः कवची खड्गी चापबाणधरो युवा। गच्छन् मनोरथानश्यः रामा पातु स लक्ष्मणः। रामो दाशरथिः शूरो लक्ष्मणानुचरो बली। काकुत्सः पुरुषः पूर्णः कौशल्येयो रघुत्तमः। वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः। जानकी वल्लभः श्रीमान् अप्रमेयपरात्मः। इत्येतानि जपन् मद्भक्तः श्रद्धान्वितः। अश्वमेधाधिकं पुण्यं सम्प्राप्नोति निसंशयः। रामं दुर्वादलश्यामं पद्माक्षं पीतवाससम् स्तुवन्ति नाभिर्दिव्येन ते संसारिणो नरा। रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरम् काकुत्सं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकम् राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीताया पतये नमः। श्रीराम राम रघुनन्दन राम राम। श्रीराम राम भरताग्रज राम राम। श्रीराम राम रणकर्कश राम राम। श्रीराम राम शरणं भव राम राम। श्रीरामचन्द्र चरणो मनसा स्मरामि। श्रीरामचन्द्र चरणो वचसा गृह्णामि। श्रीरामचन्द्र चरणो शिरसा नमामि। श्रीरामचन्द्र चरणो शरणं प्रपद्ये। माता रामो मत्पिता रामचन्द्रः। स्वामी रामो मत्सखा रामचन्द्रः। सर्वस्वं मे रामचन्द्रो दयालुर्नान्यं जाने नैव जाने न जाने। दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा। पुरतो मारुति यस्य तं वन्दे रघुनन्दनम्। लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। कूजन्तं राम रामेति मधुरं मधुराक्षसम् आरुह्य कविताशाखां वन्दे वाल्मीकोकिलाम्। आपदां पहर्तारं दातारं सर्वसम्पदाम् लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। भर्जनं भवबीजानाम् अर्जनं सुखसम्पदाम् तर्जनं यमदूतानां राम रामेति गर्जनम्। रामो राजमणिः सदा विजयते रामं रमेशं भजे। रामेण विहता निशाचरचमो रामाय तस्मै नमः। रामानास्ति परायणं परतरं रामस्य दासोऽस्म्यहम्। रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर। राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। ध्यानं ध्यायेदाजानुबाहुं धृतशरधनुषं बद्धपद्मासनस्थं पीतं वासोवसानं नौकमलदलस्पर्धिनेत्रं प्रसन्नं वामाङ्कारूढसीता मुखकमलमिल्लोचनं नीरदाभं नानालङ्कारदीप्तं ददतमुरजटामण्डनं रामचन्द्रं। चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसा महापातकनाशनम्। ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनम् जानकी लक्ष्मणोपेतं जटामुकुटमण्डितम् सासीतोर्धनुर्बाणा पाणिं नक्ताञ्चरान्तकम् स्वलीलया जगत्रातुम् आविर्भूतम् अजं विभुम्। राम रक्षां पठेत् प्राज्ञः पापघ्नीं सर्वकामदाम्। शिरो मे राघवः पातु भालं दशरथात्मजा। कौसल्येयो दृशो पातु विश्वामित्रः प्रियः श्रुति। घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः। जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः। स्कन्दो दिव्यायुधः पातु भुजो भग्ने सकारमुखः। करौ सीतापतिः पातु हृदयं दामदग्निजित्। मध्यं पातु खरध्वंसी नाभिं जाम्यवदाश्रयः। सुग्रीवेशः कटी पातु सत्तनी हनुमत्प्रभुः। उरु रघुत्तमा पातु रक्षः कुलविनाशकृत्। जानुनी सेतुकृत् पातु जङ्गे दशमुखान्तकः। पादो विभीषणः श्रीदा पादो रामोऽखिलं वपु। एतां रामबलोपेतां रक्षां यः सुकृती पठेत्। शचिरायुः सुखी पुत्री विजयी विनयी भवेत्। पातालभूतलव्योमाचारणच्छद्मचारिणः। न दृष्टमपि शस्ताक्षे रक्षितां रामनामभिः। रामेति रामभद्रेति रामचन्द्रेति वा स्मरन्। नरो निलिप्यते पापै भुक्तिं मुक्तिं च विन्दति। जगज्जयकेत्रमन्त्रेण रामनाम्नाभिरक्षितम्। यः कण्ठे धारयेतस्य करस्थाः सर्वसिद्धयः। वज्रपञ्जरनामेदं यो रामकवचं स्मरेत्। अव्याहताज्ञा सर्वत्र लभते जयमङ्गलम्। आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हरः। तथा लिखितवान् प्रातः प्रबुद्धो बुद्धकौशिकः। आरामाकलवीक्षाणां विरामः सकलापदाम्। अविरामस्त्रिलोकानां रामः श्रीमान् सनप्रभुः। तरुणो रूपसम्पन्नौ सुकुमारो महाबलौ। पुण्डरीकविशालाक्षौ चीरकृष्णाजिनाम्बरौ। फलमूलासिनौ दान्तौ तापसौ ब्रह्मचारिणौ। पुत्रो दशरथश्चेतो भ्रातरो रामलक्ष्मणौ। शरण्यो सर्वसत्त्वानां श्रेष्ठो सरधनुष्मताम्। रक्षाकुलनिहन्तारौ त्रायतां नो रघुत्तमौ। आत्मसज्जधनुषा विशस्पृशा वक्षया शृङ्गनिषङ्गशङ्गिनौ। रक्षणाय मम रामलक्ष्मणा वग्रतः पथि सदैव गच्छताम्। सन्नद्धः कवची खड्गी चापबाणधरो युवा। गच्छन् मनोरथानश्यः रामः पातु स लक्ष्मणः। रामो दाशरथिः शूरो लक्ष्मणानुचरो बली। काकुत्सः पुरुषः पूर्णः कौशल्येयो रघुत्तमः। वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः। जानकी वल्लभः श्रीमान् अप्रमेयपरात्मः। इत्येतानि जपन् नित्यं मद्भक्तः श्रद्धान्वितः। अश्वमेधाधिकं पुण्यं सम्प्राप्नोति निसंशयः। रामं दुर्बादलश्यामं पद्माक्षं पीतवाससं। स्तुवन्ति नाभिर्दिव्येन ते संसारिणो नरा। रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरम्। काकुत्सं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकम्। राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं। वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं। रामाय रामभद्राय रामचन्द्राय वेधसे। रघुनाथाय नाथाय सीताया पतये नमः। श्रीराम राम रघुनन्दन राम राम। श्रीराम राम भरताग्रज राम राम। श्रीराम राम रणकर्कश राम राम। श्रीराम राम शरणं भव राम राम। श्रीरामचन्द्र चरणो मनसा स्मरामि। श्रीरामचन्द्र चरणो वचसा गृह्णामि। श्रीरामचन्द्र चरणो शिरसा नमामि। श्रीरामचन्द्र चरणो शरणं प्रपद्ये। माता रामो मत्पिता रामचन्द्रः। स्वामी रामो मत्सखा रामचन्द्रः। सर्वस्वं मे रामचन्द्रो दयालुर्नान्यं जाने नैव जाने न जाने। दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा। पुरतो मारुति यस्य तं वन्दे रघुनन्दनम्। लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं। कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं। वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। कूजन्तं राम रामेति मधुरं मधुराक्षसम् आरुह्य कविताशाखां वन्दे वाल्मीकोकिलाम्। आपदां पहर्तारं दातारं सर्वसम्पदाम् लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। भर्जनं भवबीजानाम् अर्जनं सुखसम्पदाम् तर्जनं यमदूतानां राम रामेति गर्जनम्। रामो राजमणिः सदा विजयते रामं रमेशं भजे। रामेणाभिहता निशाचरचमो रामाय तस्मै नमः। रामानास्ति परायणं परतरं रामस्य दासोऽस्म्यहम्। रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर। राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। ध्यानं ध्यायेदाजानुबाहुं धृतशरधनुषं बद्धपद्मासनस्थं पीतं वासोवसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नं वामाङ्कारूढसीता मुखकमलमिल्लोचनं नीरदाभं नानालङ्कारदीप्तं ददतमुरजटामण्डनं रामचन्द्रम्। चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसा महापातकनाशनम्। ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनम् जानकी लक्ष्मणोपेतं जटामुकुटमण्डितम् सासीतूर्णधनुर्बाणा पाणिं नक्ताञ्चरान्तकम् स्वलीलया जगत्रातुम् आविर्भूतम् अजं विभुम्। राम रक्षां पठेत् प्राज्ञः पापघ्नीं सर्वकामदाम् शिरो मे राघवः पातु भालं दशरथात्मजा। कौसल्येयो दृशो पातु विश्वामित्रः प्रियः श्रुति। घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः। जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः। स्कन्दो दिव्यायुधः पातु भुजो भग्ने सकारमुखः। करौ सीतापतिः पातु हृदयं दामदग्निजित्। मध्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः। सुग्रीवेशः कटी पातु सत्तनी हनुमत्प्रभुः। उरु रघुत्तमा पातु रक्षः कुलविनाशकृत्। जानुनी सेतुकृत् पातु जङ्गे दशमुखान्तकः। पादो विभीषणः श्रीदा पादो रामोऽखिलं वपु। एतां रामबलोपेतां रक्षां यः सुकृती पठेत् सचिरायुः सुखी पुत्री विजयी विनयी भवेत्। पातालभूतलव्योमाचारणच्छद्मचारिणः न दृष्टमपि शस्ताक्षे रक्षितां रामनामभिः। रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो निलिप्यते पापै भुक्तिं मुक्तिं च विन्दति। जगज्जगेत्रमन्त्रेण रामनाम्नाभिरक्षितम् यः कण्ठे धारयेत् तस्य करस्थाः सर्वसिद्धयः। वज्रपञ्जरनामेदं यो रामकवचं स्मरेत् अव्याहताज्ञा सर्वत्र लभते जयमङ्गलम्। आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हरः। तथा लिखितवान् प्रातः प्रबुद्धो बुद्धकौशिकः। आरामाकलवीक्षाणां विरामः सकलापदाम् अविरामस्त्रिलोकानां रामः श्रीमान् सनप्रभुः। तरुणो रूपसम्पन्नौ सुकुमारो महाबलौ पुण्डरीकविशालाक्षो चीरकृष्णाजिनाम्बरौ फलमूलासिनो दान्तो तापसो ब्रह्मचारिणौ पुत्रो दशरथश्चेतो भ्रातरो रामलक्ष्मणौ। शरण्यो सर्वसत्त्वानां श्रेष्ठो सरधनुष्मताम् रक्षाकुलनिहन्तारो त्रायतां नो रघुत्तमौ। आत्मसज्जधनुषा विशस्पृशा वक्षया शृङ्गनिषङ्गशङ्गिनौ रक्षणाय मम रामलक्ष्मणा वग्रतः पतिसदैव गच्छताम्। सन्नद्धः कवची खड्गी चापबाणधरो युवा। गच्छन् मनोरथानश्यः रामापातु स लक्ष्मणः। रामो दाशरथिः शूरो लक्ष्मणानुचरो बली। काकुत्सः पुरुषः पूर्णा कौशल्येयो रघुत्तमः। वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः। जानकी वल्लभः श्रीमान् अप्रमेयपराक्रमः। इत्येतानि जपन् नित्यं मद्भक्तः श्रद्धान्वितः। अश्वमेधाधिकं पुण्यं सम्प्राप्नोति निसंशयः। रामं दुर्वादलश्यामं पद्माक्षं पीतवाससं। स्तुवन्ति नाभिर्दिव्येन ते संसारिणो नरा। रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरम्। काकुत्सं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकम्। राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं। वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं। रामाय रामभद्राय रामचन्द्राय वेधसे। रघुनाथाय नाथाय सीताया पतये नमः। श्रीराम राम रघुनन्दन राम राम। श्रीराम राम भरताग्रज राम राम। श्रीराम राम रणकर्कश राम राम। श्रीराम राम शरणं भव राम राम। श्रीरामचन्द्र चरणो मनसा स्मरामि। श्रीरामचन्द्र चरणो वचसा गृह्णामि। श्रीरामचन्द्र चरणो शिरसा नमामि। श्रीरामचन्द्र चरणो शरणं प्रपद्ये। माता रामो मत्पिता रामचन्द्रः। स्वामी रामो मत्सखा रामचन्द्रः। सर्वस्वं मे रामचन्द्रो दयालुर्नान्यं जाने नैव जाने न जाने। दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा। पुरतो मारुति यस्य तं वन्दे रघुनन्दनम्। लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं। कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं। वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। कूजन्तं राम रामेति मधुरं मधुराक्षसम्। आरुह्य कविताशाखां वन्दे वाल्मीकोकिलाम्। आपदां पहर्तारं दातारं सर्वसम्पदाम्। लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। भर्जनं भवबीजानाम् अर्जनं सुखसम्पदाम्। तर्जनं यमदूतानां राम रामेति गर्जनम्। रामो राजमणिः सदा विजयते रामं रमेशं भजे। रामेणाभिहता निशाचरचमो रामाय तस्मै नमः। रामानास्ति परायणं परतरं रामस्य दासोऽस्म्यहम्। रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर। राम रामेति रामेति रमे रामे मनोरमे। सहस्रनाम तत्तुल्यं राम नाम वरानने। ध्यानं ध्यायेदाजानुबाहुं धृतशरधनुषं बद्धपद्मासनस्थं। पीतं वासो वसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नं। वामाङ्कारूढसीता मुखकमलमिल्लोचनं नीरदाभं। नानालङ्कारदीप्तं ददतमुरजटामण्डनं रामचन्द्रम्। चरितं रघुनाथस्य शतकोटिप्रविस्तरम्। एकैकमक्षरं पुंसा महापातकनाशनम्। ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनम्। जानकी लक्ष्मणोपेतं जटामुकुटमण्डितम्। सासीतोर्धनुर्बाणा पाणिं नक्ताञ्चरान्तकम्। स्वलीलया जगत्रातुम् आविर्भूतम् अजं विभुम्। राम रक्षां पठेत् प्राज्ञः पापाद्धिं सर्वकामदाम्। शिरो मे राघवः पातु भालं दशरथात्मजा। कौसल्येयो दृशो पातु विश्वामित्र प्रियः श्रुति। घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः। जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः। स्कन्दो दिव्यायुधः पातु भुजो भग्ने सकारमुखः। करौ सीतापतिः पातु हृदयं दामदग्निजित्। मध्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः। सुग्रीवेशः कटी पातु सप्तनी हनुमत्प्रभुः। उरु रघुत्तमा पातु रक्षः कुलविनाशकृत्। जानुनी सेतुकृत् पातु जङ्गे दशमुखान्तकः। पादो विभीषणः श्रीदा पादो रामोऽखिलं वपु। एतां रामबलोपेतां रक्षां यः सुकृती पठेत्। सचिरायुः सुखी पुत्री विजयी विनयी भवेत्। पातालभूतलव्योमाचारणच्छद्मचारिणः। न दृष्टमपि शस्ताक्षे रक्षितां रामनामभिः। रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो निलिप्यते पापै भुक्तिं मुक्तिं च विन्दति। जगज्जगेत्रमन्त्रेण रामनाम्नाभिरक्षितम्। यः कण्ठे धारयेतस्य करस्थाः सर्वसिद्धयः। वज्रपञ्जरनामेदं यो रामकवचं स्मरेत्। अव्याहताज्ञा सर्वत्र लभते जयमङ्गलम्। आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हरः। तथा लिखितवान् प्रातः प्रबुद्धो बुद्धकौशिकः। आरामाकलवीक्षाणां विरामः सकलापदाम्। अविरामस्त्रिलोकानां रामः श्रीमान् सनप्रभुः। तरुणो रूपसम्पन्नौ सुकुमारो महाबलौ। पुण्डरीकविशालाक्षौ चीरकृष्णाजिनाम्बरौ। फलमूलासिनौ दान्तौ तापसौ ब्रह्मचारिणौ। पुत्रो दशरथश्चेतो भ्रातरो रामलक्ष्मणौ। शरण्यो सर्वसत्त्वानां श्रेष्ठो सरधनुष्मताम्। रक्षाकुलनिहन्तारो त्रायतां नो रघुत्तमौ। आत्मसज्जधनुषा विशस्पृशा वक्षया शृङ्गनिषङ्गशङ्गिनौ। रक्षणाय मम रामलक्ष्मणा वग्रतः पथि सदैव गच्छताम्। सन्नद्धः कवची खड्गी चापबाणधरो युवा। गच्छन् मनोरथानश्यः रामा पातु स लक्ष्मणः। रामो दाशरथिः शूरो लक्ष्मणा नृचरो बली। काकुत्सः पुरुषः पूर्णा कौशल्येयो रघुत्तमः। वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः। जानकी वल्लभः श्रीमान् अप्रमेयपरात्मः। इत्येतानि जपन् नित्यं मद्भक्तः श्रद्धान्वितः। अश्वमेधाधिकं पुण्यं सम्प्राप्नोति निसंशयः। रामं दुर्वादलश्यामं पद्माक्षं पीतवाससं। स्तुवन्ति नाभिर्दिव्येन ते संसारिणो नरा। रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरम्। काकुत्सं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकम्। राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं। वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं। रामाय रामभद्राय रामचन्द्राय वेधसे। रघुनाथाय नाथाय सीताया पतये नमः। श्रीराम राम रघुनन्दन राम राम। श्रीराम राम भरताग्रज राम राम। श्रीराम राम रणकरकस राम राम। श्रीराम राम शरणं भव राम राम। श्रीरामचन्द्र चरणो मनसा स्मरामि। श्रीरामचन्द्र चरणो वचसा गृह्णामि। श्रीरामचन्द्र चरणो शिरसा नमामि। श्रीरामचन्द्र चरणो शरणं प्रपद्ये। माता रामो मत्पिता रामचन्द्रः। स्वामी रामो मत्सखा रामचन्द्रः। सर्वस्वं मे रामचन्द्रो दयालुर्नान्यं जाने नैव जाने न जाने। दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा। पुरतो मारुति यस्य तं वन्दे रघुनन्दनम्। लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथम्। कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। कूजन्तं राम रामेति मधुरं मधुराक्षसम् आरुह्य कविताशाखां वन्दे वाल्मीकोकिलाम्। आपदां पहर्तारं दातारं सर्वसम्पदाम् लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। भर्जनं भवबीजानाम् अर्जनं सुखसम्पदाम् तर्जनं यमदूतानां राम रामेति गर्जनम्। रामो राजमणिः सदा विजयते रामं रमेशं भजे। रामेण विहता निशाचरचमो रामाय तस्मै नमः। रामानास्ति परायणं परतरं रामस्य दासोऽस्म्यहम्। रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर। राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने।